प्रपद्ये तं सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं वल्लिकपूर्ववीरं नमामि संसारसमुद्रसेतुं नमामि संसारसमुद्रसेतुम् अवन्तिकायां गीतावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकालमहासुरेशं वन्दे महाकालमहासुरेशं कावेरिकारणगतयो पवित्रे समागमे सज्जनकारणाय सदैव माता त्रिपुरे वसन्तं ओंकारमीशं शिवमेकमीडे ओंकारमीशं शिवमेकमीडे पूर्वोत्तरे प्रज्वलिकानि जाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि श्रीवैद्यनाथं तमहं नमामि श्यामे सदङ्गे नरले विरम्ये विभूषिताङ्गं गिरिदेशभोगे सर्वविमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये श्रीनागनाथं शरणं प्रपद्ये महाद्रिवासे सम्पूज्यमानं सततं मुनीन्द्रे सुरासुरैश्चमूलगात्रे केदारमीशं शिवमेकमीडे केदारमीशं शिवमेकमीडे सह्याद्रिशीशे विमले वसन्तं गोदावरीतीरपवित्रदेशे यज्ञशनात्पादकमाशुनाशं प्रयाति तं त्रयम्बकमीशमीडे प्रयाति तं त्रयम्बकमीशमीडे सुताम्रकर्णी जलराशियोगे निबद्धसेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि रामेश्वराख्यं नियतं नमामि चन्द्रागिरीशाकिनीकासमाद्रे विषेयमाणं विशिताशतञ्च सदैव भीमादिपरप्रसीदं तं शङ्करं भक्तहितं नमामि तं शङ्करं भक्तहितं नमामि सानन्दमानन्दवने वसन्तम् आनन्दकन्दम् अथपावकन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये इलापुरे रम्यविशालकेसरि सम्मूलसन्तं च जगद्वेदनं वन्दे महोदारतरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये कृष्णेश्वराख्यं शरणं प्रपद्ये ज्योतिर्मयद्वादशीलकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुजोक्तिभक्त्या फलं तदालोक्य निजं भजे च फलं तदालोक्य निजं भजे च द्वादशज्योतिर्लिङ्गस्तोत्रं संसन्नं शिवस्तोत्राणि